मूकपञ्चशती मन्दस्मितशतकम् श्लोकास् 31-40। चेतः शीतलयन्तु नः पशुपतेर् आनन्दजीवातवो नम्राणाम् नयनाद्वसीमसुशर चन्द्रातपोपक्रमाः संसाराख्यसरोरुहा करखली कारे तुषारोत्कराः कामाक्षी स्मर कीर्तिभिः जनिकरास् त्वन्मन्दहासाङ्कुराः कर्मौघाख्यतमः कचाकचिकरान् कामाक्षि सञ्चिन्तये त्वन्मन्दस्मितरोचिषाम् त्रिभुवन क्षेमङ्करानङ्कुरान् ये वक्त्रम् शिशिरक्श्रियो विकसितम् चन्द्रातपाम्बोरुह द्वेषोद्दोषणचातुरीमिव तिरस्कर्तुम् परिष्कुर्वते कुर्युर्नः कुलशैलराजतनये कूलङ्कषम् मङ्गलम् कन्दस्पर्दनचुञ्चवस्तव शिवे मन्दस्मितप्रक्रमाः ये कामाक्षि समस्तसाक्षिनयनम् सन्तोषयन्तीश्वरम् कर्पूरप्रकरा इव प्रसृमराः पुंसामसाधारणाः कम्रेण स्नपयस्व कर्मकुहना चोरेण मारागम व्याख्याशिक्षणदीक्षितेन विदुषा मक्षीण लक्ष्मीपुषा कामाक्षी स्मितकन्दलेन कलुष स्फोटक्रिया चुञ्चुना कारुण्यामृतवीचिका विहरण प्राचुर्यधुर्येण मा त्वन्मन्दस्मितकन्दलस्य नियतम् कामाक्षि शङ्कामहे बिम्बः कश्चन नूतन प्रचलितो नैषाकरः शीकरः किञ्च क्षीरपयोनिधिः प्रतिनिधिः स्वर्वाहिनी वीचिका बिभ्वो कोऽपि विडम्ब एव कुहना मल्लीमतल्लीरुचः दुष्कर्मार्कनिसर्गकर्कशमः सम्पर्कतप्तमिलत् पङ्कम् शङ्करवल्लभे मम मनः काञ्चीपुरालङ्किये अम्ब त्वन्मृदुलस्मितामृतरसे मङ्क्त्वा विधूय व्यताम् आनन्दोदय सौदशृङ्गपदवीम् आरोढुमाकाङ्क्षति नम्राणाम् नगराजशेखरसुते नाकालयानाम् पुरः कामाक्षी त्वरया विपत्प्रशमने कारुण्यधारा किरन् आगच्छन्तमनुग्रहम् प्रकटयन् आनन्दबीजानि ते नासीरे मृदुहास एव तनुते नाते सुधाशीतलः कामाक्षी प्रतमान विभ्रमनिधिः कन्दर्पदर्पप्रसूः मुग्धस्ते मृदुहास एव गिरिजे मुष्णातु मे किल्बिषम् यम् द्रष्टुम् विहिते करग्रह उमे शम्भुस्त्रपामीलितम् स्वैरम् कारयति स्म ताण्डव विनोद आनन्दिना तण्डुना।
क्षुण्णम् केनचिदेव धीरमनसा कुत्रापि नानाजनैः कर्मग्रन्थिनियन्त्रितैरसुगमम् कामाक्षि सामान्यतः मुक्तैर्द्रष्टुमशक्यमेव मनसा मूढस्य मे मौक्तिकम् मार्गम् दर्शयतु प्रदीप इव ते मन्दस्मितश्रीरियम् ज्योत्स्नाकान्तिभिरेव निर्मलतरम् नैशाकरम् मण्डलम् हंसैरेव शरद्विकाससमये व्याकोचमम्भोरुहम् स्वच्छैरेव विकस्वरैरुडुगणैः कामाक्षि बिम्बम् दिवः पुण्यैरेव मृदुस्मितैस्तव मुखम् पुष्णाति शोभाबरम् श्रीमात्रे नमः।